बलक्षयाय लीलापि वाक्यानासक्ति बोधने भक्तार्थे मारणं चास्य कंसस्यापि तथैव प्रतिबंध निवृत्त्यार्थं तावत् भगवत्कृतं निरोधार्थे अपि मुक्ताय पूर्वस्मात् च विशिष्टता बोधिता ज्ञान कथनात् आसक्ति चेते त्रिविधा सर्व एवेते गुणान्तितो अपि सात्विक अथवा ते पुनर्वाच्यात् ते को माचिता स्वतः निरोधा सकला प्रोक्ता पितरो पर्वतो अधिको पूर्वाध्याय युद्धार्थम चाणूर कारणयुक्तम आहवतो न निवर्तेति शास्त्रार्थ हीन बलेन युद्धार्थम प्रवृत्ता विद्या एवमिति चर्चितो विचारित संकल्पो येन यस वाचर्वा ही विचारा आकृता अविचार्य चेत दुर्बलेन स युद्धम कुर्यात् तदा दोषो भवेत् किंच भगवान तद हृदय अभिज्ञानाति युद्ध भावे निवर्तयति शंका तो नास्ति त्या मधुसूदन यो मधुमपि हन्ति तथायं को वराकति अतएव संसाद निकटे संबंधो जात अथेति प्रथमं चाणूरस्य पश्चात् पुनः स्वस्वस्मिन् नियोजितम् भिन्न पक्षे मारितो दूरीकृतो वा अथ तदनन्तरं चाणूरम् आमाससाद मुष्टिकं तु रोहिणी श्रुतेति मुष्टिको अपि प्रयोजक बिभेति च स्वतः स्वयमेव उक्तवान् तथापि चाणूरे संलग्नेन तद्वाक्यात् स्वयमपि संलग्न न तदुचितमिति रोहिणी श्रुतेति उक्तम् मलयुद्ध प्रकारेण प्रवृत्ताविति तदा चतुर्भिः बल शिक्षा च माया च प्रसादाश्च गुरु तथा चतुरो अपि निराकार्य का आश्लोक चतुष्टयम् हस्ताभ्यामिति हस्ताग्रे हस्ता अग्रे दत्त्वा पादाग्रं विचकर्षतु प्रथमं सनत्वया त्वयाः अन्योन्यं प्रसय विजिगीषया आकर्षणं कृतवन्तः एनेव आकृष्टो पर आकृष्टो भवति स पराजितो भवति इति अंगुलीयानां बन्धनं परस्परम् उभयोः अतएव जये महान् बलत्वम् अतः साक्षात् सर्वांगेषु संयोगेन युद्धमः अरत्नेद्वयेति हस्तमध्ये उभयत्रापि हस्त संबन्धम् अरत्नेवाच्यो भवति तथा जानोद्वयमपि अधोभाग सहित जानोद्वयेन संवेष्टितं भवति क्रमेण चतुष्टयं वा उद्धर्तनं शिरसेनान् उरसा उरः एवं तौ अन्योन्यम् अभिमुख्येन जग्नतु बलशिक्षे निरूप्यते माया शास्त्रीय प्रकारमः परिभ्रामयति परितो भ्रामणम् एकस्यैव न ततो दूरे विक्षिप्त तत पुनरागत्यो परिरम्भं गाढम् आलिङ्गनं ततो मिलितेनैव भूमाव पाननम् एवं चत्वार एकम् एकत्र ततो विशिष्टो उत्सर्पणं मूर्धं प्रक्षेप आपसर्पणं हत्वा पश्चात् सर्पणम् अधः सर्पणं च पतितो मल्लः ऊर्ध्वसर्पणेनापि उपरीतनं जयति उपरीतनो वा अधस्तान एवं अन्योन्यं प्रतिरुद्धताम् अन्योन्यं स्वबलं यथा प्रतिबद्धं भवति तथा प्रसादेन अधिप्राप्ते प्रकारे युद्धमः उत्थापनयति उपविष्टं स्थिरं प्रतिज्ञाय उत्थापनं करोति स जयति यः ऊर्ध्वं तिष्ठति स उत्तमयति सोऽपि जयति यथा यः स्थिरो भवति न च यश्चालयति प्रतिरक्ष स्थूल कर्पाश इव चाणूरे द्वौ सूक्ष्मेति निष्ठुरम् अग्रे एव भवत् तथापि स्त्रियो मुग्धा सहमाना सहृदयस्थं भावं प्रकृतवत्ययिता तदेति एकादशमी तथा सप्तमी दष्टवर्णं भगवच्चरित्रत्वाय चतुर्भिः स्वनिन्दार्थं गोपिका अस्तोत्रमिति तत्प्रथमं यद् दष्टा खिन्नायाम् आक्रोशार्थं प्रवृत्तिमः यदहं बाल अबल युद्धमेवेति ऊचु एतद् अबाल बल युद्धम् उक्तमिति तथा तत्सदोष अपि अग्रे ऊचुरिति केचित् युद्धमालक्ष्य वा समेता बलाबलतो युद्धं बलं वा अबलं च उरुभय यत्र ध्यानाय स्त्रीणां वचनमिति कदाचित् उपेक्षां कुर्यादिति स्निग्धे स्नेहस्य अयं गुण यः समर्थेन असमर्थेन बुद्धिरपि समूह बाहुल्ये अपि सम्यक् श्रवणं भवति इति 10 विधा वा बाललीलया सगुणा न च नवविधानि निर्गुणा इति
एवं 10 प्रकार समूह ततेका अभिनिविष्टा अन्याय सहमानाम आहुः महानायमिति बतेति खेदे कथम एव अकस्मात् अनर्थ प्रवृत्ति अयम महान एव धर्म एषां राजसभासदं भविष्यति यद्यपि राजसंबंधम एव धर्म तथापि सभा संबंध तथापि अधिकार सर्वापेक्षा अयम महान एव धर्म तमेव निमित्तं वा ये बाल बल युद्ध इति एको बाल अप्रो बलवान इति तयोर्जम शास्त्र विरुद्धम इति तथापि राजा पश्यतः राजा ही धर्ममूर्ति तस् दर्शन सूत्रम अधिकृते अन्य अन्यायो न कर्तव्य इति अतः राज्ञ पश्यतो अपि सतः अनिच्छन्ति इति अनेन राजा अपि एवं ज्ञास्यति एते सर्वत्रैव भूता दुष्टा इति ततो दुष्टापकारो अपि भविष्यति तासामाशयः ननु भगवान अपि सर्वलोके क्लिष्टा अतो न अधर्मो भविष्यति चेत् तत्र ध्रुव व्रजसार सर्वांगाविति च नहि बाधित अर्थम वेदो अपि बोधयति भगवतो अंगानि कोमलानि अनुभव सिद्धम मल्लानां च अंगानि कठिनानि अपि लोकवसिति किंच एता उभो यतो च सूक्ष्मो यत्र आकृति तत्र गुणा इति न्यायेन विरोधो अत्र प्रदर्शितः यदा व्रजाद् अति सारभूतानि सर्वांगानि अयो सूत्रां मल्लो मल्ल विद्यायां निपुणो तथापि शैलेन्द्र सन्निभो महामेरु तुल्यो आयतो बालको वा अति सुकुमारो क अत्यंतं सुकुमाराणाम् अंगानि नियो वयसा तो किशोरो लोके किशोरावपि देहवशात् बीजादिवशात् प्राप्त यौवनानि एव अभवत् तदपि नास्तीत्या न प्राप्तं यौवनं याभ्यामिति न समास स्पष्टतया प्रदर्शनार्थम् एवं अधर्म हेतुभूतं न्याय विरोधं निरूप्य केवलम् अमं धर्म येषां भविष्यति किन्तु यत् अधर्म स प्रभावेन ऐश्वर्यादिकं भुञ्जते तस्य अतिक्रमो भविष्यति धर्म व्यतिक्रमेति यस्य समाजस्य ध्रुवं धर्म व्यतिक्रमो भवेत् शुभ फलं धर्मादेवेति तदतिक्रमणेन नासेव तथा पूर्व विषम नियोगेन अधर्म धर्मनातिक्रमेति निषेधान् एवं अधर्म अस्मिन् समाजे सर्व एव उद्गत अथवा अत्र सम्यक् धर्म उत्तिष्ठेत् तथा दुःखस्य आवश्यकभावात् कदाचिदपि न स्थियम् यद्यपि दुःख असंभावनां नास्ति तथापि कारणेन उत्पत्ति विद्यमानत्वात् सूर्य निकटशयनवत् स्थेयमेव ननु एवं सति सर्वेषामेव धर्म को विशेष समाजस्य इति चेत् तथा न सभां प्रविशेदिति अथवा किमिति उच्यते निर्गन्तव्यं वा कष्टं वा स्थातव्यमिति आशङ्क्य स्वार्थमपि आहुः न सभामिति सभास्थ एव अवश्यं वक्तव्यम् अथवा सामर्थ्यं चेत् प्रथमतमेव प्राज्ञ अग्रिमार्थं सर्वध्यानान् सा सभामेव न प्रविशेत् सभायां न प्रविष्टव्यं वा समञ्जसम् अत्र येन विभ्रमं वा अब्रवं विभ्रमं वापि नरो भवति किल्वस इति च मनोवाक्यात् इति सभा आदाहुः अब्रवन् इति सभायाम् उपविष्टेन अवश्यं वक्तव्यं पुष्ट अपुष्ट वा तथा उचितं वदेत् तथापि नरकभागे स्यात् यदि वाचि वा विरुद्धं वदेत् अन्यायं पुष्ट अपुष्ट वा पुष्ट चेत् न जानन्नपि अहं जाने इति वदेत् सो स इति उच्यते एवं त्रिविधापि एते नरकभाजो भवन्ति सभायां प्रविशयन् सभा स्मरणेन तद्गत गुणदोषाणामपि स्मरणम् आवश्यकम् इति तथा उक्तं किल्बिषम् आवश्यकम् नरक ननु भगवतो अपि बलम् अवश्यम् अस्ति कुल्यापीडा वधात् तथा बलात् शत्रुम् अभिहत इति शत्रुं च अभिहत बालात् मलशब्दात् कुर्वत कृष्णस्य सदानन्दस्य अस्माकं च वयस्य वदनाम्बुजं प्रस्वेदनं जलैर्व्याप्त पश्यत यद्यपि अधिक बलं समं वा लोकस्यात् तदा शत्रोरिव अस्यापि श्रमो न स्यात्
शब्दस्य समर्थस्य इति लोके प्रसिद्धि।